नमो नमः। षष्ठकक्ष्यायाः रुचिरा इति पाठपुस्तकस्य अनुशिक्षणे स्वागतम्। द्वितीयः पाठः आकारान्तस्त्रीलिङ्गः। अस्मिन् भागे अभ्यासभागं पठामः। प्रथमः अभ्यासः क भागः। उच्चारणं कुरुत। प्रियछात्राः, अत्र केचन शब्दाः सन्ति, तेषाम् उच्चारणं कुर्मः। प्रथमम् अहं वदामि, भवन्तः अनुकुर्वन्तु। छात्रा, छात्रा, छात्रा। लता, लता, लता। प्रयोगशाला, प्रयोगशाला, प्रयोगशाला। लेखिका, लेखिका, लेखिका। माला, माला, माला। सेविका, सेविका, सेविका। नौका, नौका, नौका। छुरिका, छुरिका, छुरिका। कलिका, कलिका, कलिका। गायिका, गायिका, गायिका। अत्र विद्यमानाः शब्दाः आकारान्तस्त्रीलिङ्गशब्दाः सन्ति। प्रथमः अभ्यासः ख भागः। अत्र कानिचन चित्राणि सन्ति, तानि दृष्ट्वा तेषां नामानि उच्चारयामः। सूचिका, पिपीलिका, कुञ्चिका, द्विचक्रिका, उत्पीठिका, मक्षिका, अग्निपेटिका, मापिका, वीणा। एते शब्दाः कस्मिन् लिङ्गे सन्ति? एते शब्दाः अपि आकारान्तस्त्रीलिङ्गे सन्ति। द्वितीय अभ्यासस्य क भागः। वर्णसंयोजनं कृत्वा पदं कोष्ठके लिखत। अत्र वर्णाः पृथक् पृथक् कृत्वा लिखिताः सन्ति। वयं तान् योजयामः। यथा क, उ, र, उ, त, अः इति वर्णानां योजनेन किं भवति? कुरुतः इति पदं भवति। तत् कथम् इति पश्यन्तु। क तथा उ मेलनेन कु भवति। र, उ इति रु, त, अः इति तः। सर्वे वर्णाः यदा मिलन्ति तदा कुरुतः भवति। एवं प्रकारेण अन्यशब्दान् लिखामः। उ, द, य, आ, न, ए एतान् वर्णान् योजयामः, तदा कः शब्दः भवति? उ इति स्वरः अस्ति। तथैव लिखामः। द, य, आ इति द्या। न, ए इति ने, उद्याने। स, थ, आ, ल, इ, क, आ इति योजनेन कः शब्दः भवति? स, थ, आ। स्था, ल, इ, लि, क, आ, का। स्थालिका भवति। घ, अ, ट, इ, क, आ इति वर्णयोजनं कुर्मः। तदा घ, अ, घ, ट, इ, टि, क, आ, का। घटिका भवति। स, त, र, इ, ल, इ, ङ, ग, अः इति वर्णान् योजयामश्चेत् कः शब्दः भवति? स, त, र, इ, स्त्री।
ल इ लि ङ ग अः ङः स्त्रीलिङ्गः भवति। म आ प इ क आ वर्णयोजनेन कः शब्दः भवति? म आ मा प इ पि क आ का मापिका भवति। द्वितीय अभ्यासस्य ख भागः पदानां वर्णविच्छेदं प्रदर्शयत। गत अभ्यासे वयं वर्णयोजनं कृतवन्तः। अत्र वर्णविभागं कुर्मः। उदाहरणं पश्यन्तु। कोकिले शब्दस्य वर्णविच्छेदः भवति क ओ क इ ल ए अर्थात् कोकिले इति पदे को कि ले इति अक्षराणि सन्ति। को इत्यत्र क ओ, कि इत्यत्र क इ, ले इत्यत्र ल ए वर्णाः सन्ति। धाविकाः इति पदे धा वि काः इति अक्षराणि सन्ति। धा इत्यत्र ध आ, वि इत्यत्र व इ, काः इत्यत्र क आः इति वर्णाः सन्ति। कुञ्चिका इति पदे कु ञ्चि का इति अक्षराणि सन्ति। कु इत्यत्र क उ, ञ्चि इत्यत्र ञ च इ, का इत्यत्र क आ वर्णाः सन्ति। खट्वा पदे ख ट्वा इति अक्षराणि सन्ति। ख इत्यत्र ख अ, ट्वा इत्यत्र ट व आ इति वर्णाः सन्ति। छुरिका पदे छु रि का इति अक्षराणि सन्ति। छु इत्यत्र छ उ, रि इत्यत्र र इ, का इत्यत्र क आ इति वर्णाः सन्ति। तृतीयः अभ्यासः चित्रं दृष्ट्वा संस्कृतपदं लिखत। प्रियछात्राः चित्राणि पश्यन्तु, लिखन्तु च। का अस्ति उत्पीठिका, एषा का पेटिका। का अस्ति नौका, का चटका, एषा का महिला। अत्र का अस्ति मापिका अस्ति। चतुर्थः अभ्यासः वचनानुसारं रिक्तस्थानानि पूरयत। अत्र आकारान्तस्त्रीलिङ्गशब्दाः सन्ति। एते प्रथमा विभक्तौ सन्ति। क्रमेण रिक्तस्थानं पूरयामः। प्रथमम् उदाहरणं पश्यन्तु। लता शब्दस्य एकवचने लता, द्विवचने लते, बहुवचने लताः इति रूपाणि भवन्ति। यथा उदाहरणम् अस्ति तथैव अन्यान् अपि क्रमानुसारं लिखन्तु। एकवचने गीता, द्विवचने किं रूपं भवति? द्विवचने गीते भवति। बहुवचने गीताः इति रूपम् अस्ति। द्विवचने पेटिके इति अस्ति। एकवचने बहुवचने च किं किं रूपं भवति? एकवचने पेटिका, बहुवचने पेटिकाः इति भवति। सम्पूर्णं पठामः। पेटिका, पेटिके, पेटिकाः। खट्वाः इति बहुवचनरूपं दत्तम् अस्ति। अस्य एकवचनरूपं खट्वा अस्ति। द्विवचने खट्वे इति रूपं भवति। सम्पूर्णं पठामः। खट्वा, खट्वे, खट्वाः। सा इति एकवचने। द्विवचने किं? द्विवचने ते। बहुवचने किं रूपं भवति? ताः इति भवति। रोटिके इति द्विवचने अस्ति। एकवचने किं रूपं भवति? रोटिका। बहुवचने रोटिकाः। आगच्छन्तु एतान् पुनः पठामः। लता, लते, लताः। गीता, गीते, गीताः।
पेटिका पेटिके पेटिकाः खट्वा खट्वे खट्वाः सा ते ताः रोटिका रोटिके रोटिकाः। पंचमः अभ्यासः कोष्ठकात् उचितं शब्दं चित्वा वाक्यं पूरयत। अत्र उदाहरणं पश्यन्तु। बालिका पठति इति अस्ति। पठति इति क्रियापदस्य एकवचनरूपम्। कोष्ठके बालिका बालिकाः इति शब्दद्वयम् अस्ति। तयोः एकवचनपदं किम्? बालिका इति। अतः बालिका पठति इति उचितम् अस्ति। एवम् अन्यवाक्यानि रचयामः। अत्र पश्यन्तु। क चरतः कोष्ठके अजा अजे इति स्तः। चरतः इति द्विवचनम् अस्ति। चरतः इति पदनिमित्तं किम् उचितम् अस्ति? अत्र अजे इति द्विवचनम् उचितम्। वाक्यं भवति अजे चरतः। ख सन्ति सन्ति इति बहुवचनक्रियापदम् अस्ति। कोष्ठके बहुवचनपदं किम्? द्विचक्रिकाः। अतः द्विचक्रिकाः सन्ति इति समीचीनं वाक्यम्। ग चलति चलति इति एकवचनपदम् अस्ति। कोष्ठके के पदे स्तः? नौके नौका इति स्तः। नौके इति द्विवचनम्, नौका इति एकवचनम्। एकवचनपदं नौका एव अत्र उपयुक्तम् अस्ति। अतः नौका चलति इति वाक्यम् उचितं भवति। घ अस्ति अस्ति इत्यस्य वचनं किम्? एकवचनम्। कोष्ठकं दृष्ट्वा वदन्तु एकवचनपदं किम्? सूचिका इति। अधुना वाक्यं भवति सूचिका अस्ति इति। ङ उत्पतन्ति उत्पतन्ति इत्यस्य वचनं किम्? बहुवचनम्। कोष्ठके मक्षिकाः मक्षिके इति स्तः। तयोः बहुवचनपदं किम् अस्ति? मक्षिकाः इति बहुवचनम्। तदेव उचितम्। षष्ठः अभ्यासः सा ते ताः इत्येतेभ्यः उचितं सर्वनामपदं चित्वा रिक्तस्थानानि पूरयत। सा ते ताः एतानि स्त्रीलिङ्गस्य प्रथमाविभक्तेः सर्वनामपदानि सन्ति। प्रथमम् उदाहरणं पश्यामः। यथा लता अस्ति, सा लता। का अस्ति? सा अस्ति। अत्र लता इति स्थाने सा इति सर्वनामपदम् आगतम्। अभ्यासं पश्यन्तु। महिलाः धावन्ति, ताः महिलाः। काः धावन्ति? ताः धावन्ति। अत्र महिलाः इति बहुवचनपदम् अस्ति। अतः सर्वनामपदस्य अपि बहुवचनं ताः इति उचितं भवति। सुधा वदति, का वदति? सा वदति। जवनिके दोलतः, के दोलतः? ते दोलतः। पिपीलिकाः चलन्ति, काः चलन्ति? ताः चलन्ति। चटके कूजतः, के कूजतः? ते कूजतः। अष्टमः अभ्यासः मञ्जूषातः कर्तृपदं चित्वा रिक्तस्थानानि पूरयत। मञ्जूषायाम् एतानि कर्तृपदानि सन्ति। लेखिका बालकः सिंहाः त्रिचक्रिका पुष्पमालाः इति। क सन्ति अत्र सन्ति इति बहुवचने अस्ति। बहुवचनपदं पश्यन्तु। कोष्ठके पुष्पमालाः सिंहाः इति पदद्वयम् अस्ति। तयोः किम् उचितं? पुष्पमालाः इति उचितं भवति। तत् कथम् इति अग्रे ज्ञानं भविष्यति। ख पश्यति पश्यति इति एकवचनक्रियापदम् अस्ति। मञ्जूषायाम् एकवचनपदानि सन्ति। लेखिका बालकः
त्रिचक्रिका इति। त्रिचक्रिका पश्यति वा? न, त्रिचक्रिका न पश्यति। अतः त्रिचक्रिका उचितं नास्ति। बालकः पश्यति तथा लेखिका अपि पश्यति। वाक्यद्वयमपि स्थापयामः। लेखिका पश्यति, बालकः पश्यति। द्वयोः किम् उचितम् इति अग्रे स्पष्टं भविष्यति। ग लिखति। लेखनकार्यं कः अथवा का करोति? लेखकः अथवा लेखिका। अत्र मञ्जूषायां किं पदम् अस्ति? लेखिका। अतः ख प्रश्ने बालकः एव उचितम्। अत्र ग प्रश्ने लेखिका इति उचितम् अस्ति। घ गर्जन्ति। गर्जन्ति इति बहुवचने अस्ति। के गर्जन्ति? सिंहाः गर्जन्ति। गर्जनं सिंहाः एव कुर्वन्ति, न तु पुष्पमालाः। अतः क प्रश्ने पुष्पमालाः एव उचितं पदम् अस्ति। ङ चलति। चलति एकवचनक्रियापदम् अस्ति। अवशिष्टम् एकवचनकर्तृपदं त्रिचक्रिका अस्ति। अतः त्रिचक्रिका चलति इति उचितं वाक्यम्। अष्टमः अभ्यासः। मञ्जूषातः कर्तृपदानुसारं क्रियापदं चित्वा रिक्तस्थानानि पूरयत। मञ्जूषायाम् एतानि क्रियापदानि सन्ति: गायतः, नृत्यति, लिखन्ति, पश्यन्ति, विहरतः इति। अत्र कर्तृपदं दृष्ट्वा क्रियापदं लेखनीयम् अस्ति। आगच्छन्तु अभ्यासं पश्यामः। क सौम्या। सौम्या किं करोति? मञ्जूषायाम् एकम् एव एकवचनपदम् अस्ति, नृत्यति इति। अतः नृत्यति इति क्रियापदं समीचीनम् अस्ति। सौम्या नृत्यति। ख चटके। चटके इति द्विवचनपदम् अस्ति। मञ्जूषायां गायतः तथा विहरतः इति द्विवचनस्य पदद्वयम् अस्ति। पाठे किम् अस्ति? पाठे चटके विहरतः इति अस्ति। अतः विहरतः उचितं भवति। ग बालिके। बालिके इति द्विवचनपदम् अस्ति। बालिके किं कुरुतः? अत्र मञ्जूषायां द्विवचनस्य पदद्वयम् अस्ति। विहरतः तथा गायतः। विहरतः इति पूर्ववाक्ये आगतम्। अतः बालिके गायतः इति उचितं वाक्यम् अस्ति। घ छात्राः। अत्र छात्राः इति बहुवचनपदम् अस्ति। मञ्जूषायां लिखन्ति, पश्यन्ति इति पदद्वयं बहुवचने अस्ति। लेखनकार्यं छात्राः कुर्वन्ति। छात्राः लिखन्ति इति उचितम्। जनाः। जनाः किं कुर्वन्ति? जनाः पश्यन्ति। प्रिय छात्राः, अस्मिन् पाठे आकारान्तस्त्रीलिङ्गशब्दाः यथा दोला, घटिका, चटका, वीणा इत्यादयः, सा, ते, ताः, एषा, एते, एताः, का, के, काः इति स्त्रीलिङ्गस्य सर्वनामपदानि, वर्णसंयोजनं, वर्णविच्छेदः, कर्तृपदानुसारं क्रियापदस्य प्रयोगः, क्रियापदानुसारं कर्तृपदस्य प्रयोगः इति विषयाः पठिताः। द्वितीयः पाठः समाप्तः। अग्रिमपाठे पुनः मिलामः। धन्यवादः।